श्रीगुरुभ्यो नमः। श्रीमन्नारायणीयं 99 दशक भगवन्महिमे। विष्णोर्वीर्याणि को वा कथयतु धरणेः कश्चरेणोन्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत्। योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभियायाम् त्वद्भक्ता यत्र माद्यन्त्यमृतरसमरन्दस्य यत्र प्रवाहः। आद्यायाशेषकर्त्रे प्रतिनिमिषनवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवे यः प्रदिशति हविरादीनि यज्ञार्चनादौ। कृष्णाद्यञ्जन्म यो वा महदिह महतो वर्णयेत्सोऽयमेव प्रीतः पूर्णो यशोभिस्त्वरितमभिसरेत् प्राप्यमन्ते पदन्ते। हे स्तोतारः कवीन्द्रास्तमिह खलु यथा चेतयद्वे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपात्तलीलाकथाभिः। जानन्तश्चास्य नामान्यखिलसुखकराणीति सङ्कीर्तयध्वम्। हे विष्णो कीर्तनाद्यैस्तव खलु महतस्तत्त्वबोधं भजेयम्। विष्णोः कर्माणि सम्पश्यत मनसि सदा यैः स धर्मानबध्नात्। ज्ञानीन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोत्क्षेमकारी। वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशम्। विप्रेन्द्रा जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते। नो जातो जायमानोऽपि च समधिगतस्त्वन्महिम्नोऽवसानम्। देवश्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो। तन्त्वां संस्तौमि नानाविधनुतिवचनैरस्य लोकत्रयस्यापि ऊर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके। आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे दधुस्त्वाम्। यत्र त्वय्येव जीव जलशयनहरे सङ्गता ऐक्यमापन्। तस्याजस्य प्रभो ते विनिहितमभवत् पद्ममेकं हि नाभौ। दिक्षत्रं यत्किलाहुः कनकधरणिभृत् कर्णिकं लोकरूपम्। हे लोका विष्णुरेतद्भुवनमजनयत्तन्न जानीथ यूयम्। युष्माकं ह्यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपम्। नीहारप्रख्यमाया परिवृतमनसो मोहिता नामरूपैः। प्राणप्रीत्यैकतृप्ताश्चरथमखपरा हन्तनेच्छा मुकुन्दे। मूर्ध्नामक्ष्णां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वम्। तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि। भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहेन्द्रियादिषु आदिष्टोऽप्युद्गतत्वादमृतसुखरसं चानुभुङ्क्षे त्वमेव। यत्तु त्रैलोक्यरूपं दधदपि च ततो निर्गतानन्तशुद्धज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन्यत्। स्तोकस्ते भाग एवाखिलभुवनतया दृश्यते त्र्यंशकल्पम् भूयिष्ठं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते। गुरुवायूरप्प शरणं। हरे नमः। अव्यक्तन्ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्त्वम् व्यक्तं चाप्येतदेव स्फुटममृतरसाम्बोधिकल्लोलतुल्यम् सर्वोत्कृष्टमभीष्टां तदिह गुणरसेनैव चित्तं हरन्ती मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां कृष्णरोगात्। गुरुवायूरप्प शरणं। हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन् नमस्ते। श्रीकृष्णार्पणमस्तु।